अथ नवमोऽध्यायः। अथ दुर्गा सप्तशती नवमोऽध्यायः। ध्यानम्। वन्दोककाञ्चननिभं रुचिराक्षबालां पाशाङ्कुशौ च वरदां निजबाहुदण्डै बिभ्राणमिन्दुसकलाभरणं त्रिनेत्रमर्दाम्बिके समनिशं वपुराश्रयामि। ॐ ऋषिरोवाच। ॐ शरणागतदीनार्थ परित्राणपरायणे सर्वस्यार्तिहरे देवी नारायणे नमोऽस्तु ते। ॐ राजोवाच। विचित्रमिदमख्यातं भगवन् भवता मम युद्धिव्यासरितमाहात्म्यं रक्तबीजवदाश्रितं भूयत्सेच्छाम्यहं श्रोतुं रक्तबीजे निपातिते चकार शुम्भो यत्कर्म निशुम्भश्चातिकोपनः। ऋषिरोवाच। चकार कोपमतुलं रक्तबीजे निपातिते शुम्भासुरो निशुम्भश्च हतेष्वन्येषु चाहवे हन्यमानं महासैन्यं विलोक्यामर्षमुद्वहन् अभ्यधावनिशम्भूतं मुख्यया सुरसेनया तस्याग्रतस्तथा पृष्ठे पार्श्वयश्च महासुरा समदष्टोष्टपुटा क्रुद्धा हन्तुं देवीमुपाययौ। आजगाम महावीर्य शुम्भोऽपि सबलैर्वृत निहन्तुं चण्डिकां कोपात् कृत्वा युद्धं मातृभिः। ततो युद्धमतीवासीद्दिव्या शुम्भ निशुम्भयो शरवर्षमतीवोग्रं मेघयोरिव वर्षतो चिच्छेदास्तां सरां ताभ्यं चण्डिका सुसरोत्करैः ताडयामास चाङ्गेषु शस्त्रोगे असुरेश्वरौ। निशुम्भो निशितं खड्गं चर्म चादाय सुप्रभं ताडयन् मूर्ध्निशिम्भं देव्या वाहनमुत्तमं ताडिते वाहनदेवी क्षुरप्रेणासिमुत्तमं। निशुम्भस्यासु चिच्छेद चर्म चापेष्टचन्द्रकम् छिन्ने चर्मणि खड्गे च शक्तिं चिच्चे पशु सुर तामप्यसिद्धिदा चक्रे चक्रेणाभिमुखागतां। कोपात् मातो निशुम्भोत शूलं जग्राह दानभय आयतं मुष्टिपातेन देवी तच्चाप्य चूर्णयत्। अविद्याथ गदां सोऽपि चिक्षेप चण्डिकां प्रति सापि दिव्या त्रिशूलेन भिन्ना भस्मत्वमागता। ततः परुषु हस्तं त मायन्तं दैत्यपुङ्गवम् आहत्य देवाणोगी अपातयत भूतले। केचिन्ने तस्मिन् पतिते भूमौ निशुम्भे भीमविक्रमे भ्रातर्यतिवशं क्रुद्ध प्रयो हन्तुमम्बिकां। सरथस्तस्तथात्युच्चै गृहीत परमायुधैः भुजै अष्टाभिरतुलैर्व्याप्याशेषं बभौ नवः। तमायान्तं समालोक्य देवी शङ्खमवादयत् या शब्दं चापि धनुषः सकारातीव दुःसहं। पूरयामास ककुवो निजघण्टा स्वनेन च समस्तदैत्यसैन्यानां तेजोबधविदायिना। ततः शिम्भो महानादै त्याजीते भमहामदैः पूरयामास गगनं गां तथैव त्रिषु दशः। ततः काली समुत्पत्य गगनं स्मामताडयत् कराभ्यां तन्निनादेन प्राक्षुनास्ते तिरोहिताः। अट्टाट्टहासमशिवं शिवदूति चकारः तैः शब्दैः असुरास्त्रेषु शुम्भकोपं परं ययु। दुरात्मं तिष्ठ तिष्ठेति व्याजहारं विकायदा तदा जयत्यवेतं दिवै आकाशसंस्थितैः। शुम्भेन गतया शक्तिर्मुक्ता ज्वालातिभीषणा आयन्ति वह्निकूटा वा सानिरस्तामयुल्गया। सिंहनादेन शुम्भस्य व्याप्तं लोकं त्रयान्तरं निर्गातनिस्वनघोरो जितवानवनीपते। शुम्भमुक्तान् देवी शुम्भ तत्प्रहितान् शरान् चिच्छेद स्वसरैरुग्रैः शतशोथ सहस्रशः। ततः सा चण्डिका क्रुद्धा शूलेन विजगानतं सतदा विहतो भूमौ मूर्छितो निपपातः। ततो निशुम्भ सम्प्राप्य चेतनामातकार्मुक आजगाम शरैर्देवी कालीं केसरिणं तथा। पुनश्च कृत्वा बाहूनामायुतं धनुजेश्वर चक्रायुधेन दितितः साधयामास चण्डिकाम्। ततो भगवती क्रुद्धा दुर्गा दुर्गार्तिनाशिनी चिच्छेद तानि चक्राणि स्वसरे सायकां शतान्। ततो निशुम्भो वेगेन गदामादाय चण्डिकाम् अभ्यधावत वै हन्तुं दैत्यसेना समावृता। तस्या पततैवासु गदां चिच्छेद चण्डिका खड्गेन शीतदारेण सत्शूलं समाददे। शूलहस्तं समायन्तं निशुम्भमवरार्दनं हृदि बिभ्यात शूलेन वेगाविद्येन चण्डिका। भिन्नस्य तस्य शूलेन हृदया निःसृतो पर महाबलो महावीर्य तिष्ठेति पुरुषो वदन्। तस्य निष्क्रामतो देवी प्रहस्य सुनवत्ततः शिरश्चिच्छेद खड्गेन ततो सा वा पतद्भुवि। ततः सिंहश्चखादोग्रं दंष्ट्राक्षुण्ण शिरोधराम् असुरांस्तां तथा काली शिवदूति तथा परान्। कौमारी शक्तिनिर्भिन्ना केचिन्नेषुर्महासुरा ब्रह्माणि मन्त्रपूतेन तोयेनानिराकृता। माहेश्वरी त्रिशूलेन भिन्ना पेतुस्तथा परे बारायि तुण्डघातेन केचिच्चूर्णीकृता भुवि। खण्डं खण्डं च चक्रेण वैष्णव्या दानवा कृता वज्रेण चैन्द्रियत्ताग्र विमुक्तेन तथा परे। केचिद्दीनेषुरसुरा केचिन्नष्टामवाहवात् भक्षिताश्चापरे काली शिवदूतिमृगाधिपै। केचिद्दिनेशिरसुरा केचिन्नष्टामवाहवात् भक्षिताश्चापरे काली शिवदूतिमृगाधिपै। ॐ तत्सत् श्रीमार्कण्डेयपुराणे श्रावणिके मन्वन्तरे देवी महात्म्ये निशुम्भवधो नाम नवम शरणागतदीनार्थ परित्राणपरायणे सर्वस्यार्तिहरे देवी नारायणे नमोऽस्तु ते। यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देवी प्रसीद जगदीश्वरी। ॐ जगदम्बायै दुर्गा देव्यै नमः।